शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति शतमानं भवति शतमानकं शतमानं भवति शतायुः शतायुर्भवति शतमानकं शतमानं भवति शतायुः शतमानमिति शतमानं भवति शतायुः शतायुर्भवति शतायुः पुरुषः शतायुर्भवति शतायुः पुरुषः शतायुः पुरुषः शतायुः पुरुषः शतेन्द्रियः पुरुषः शतायुः पुरुषः शतेन्द्रियः शतायुरिति शता आयुः पुरुषः शतेन्द्रियः पुरुषः शतेन्द्रिय आयुष्यायुषि शतेन्द्रियः पुरुषः शतेन्द्रिय आयुषि शतेन्द्रिय आयुष्यायुषि शतेन्द्रिय आयुष्येवैवायुषि शतेन्द्रिय